देवराजसेव्यमान पावनाङ्घ्रिपङ्कजम् व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरम् काशिकापुरादिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाब्दितारकं परम् नीलकण्ठमीप्सितातदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरम् काशिकापुरादिनाथकालभैरवं भजे शूलटङ्कपासदण्डपाणिमादिकारणम् श्यामकायमादिदेवमक्षरं निरामयम् भीमविक्रमं प्रभुं विचित्रताण्डवप्रियम् काशिकापुराधिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहम् भक्तवत्सलं स्थिरं समस्तलोकविग्रहम् नित्यनन्मनोज्ञहेम किङ्किणीं लसत्कटिम् काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकम् कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णकेशपाशशोभिताङ्गमण्डलम् काशिकापुरादिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकम् नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पणासनं करालदंष्टुमोक्षणम् काशिकापुरादिनाथकालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिम् दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकाधरम् काशिकापुरादिनाथकालभैरवं भजे भूतसङ्गनायकं विशालकीर्तिदायकम् काशीवासिलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिम् काशिकापुरादिनाथकालभैरवं भजे काशिकापुरादिनाथकालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनं शोकमोहलोकदैन्यत्कोपतापनाशनम् ते यान्ति कालभैरवाग्रिसन्निधं ध्रुवम् ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् इति श्री शङ्कराचार्य विरचितं कालभैरवाष्टकं सम्पूर्णम्। ओम नमः शिवाय। नेक्स्ट पार्ट